वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्यतम् विघ्नं निघ्नन्ति सदं विश्वक्सेनं तमाश्रये। भवसञ्चितपापोघविध्वंसनविचक्षणं विघ्नान्धकारभास्वन्तं विश्वक्सेनं तमाश्रये। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। नमस्त्रिमूर्तये तुभ्यं प्राकृष्टे केवलात्मने गुणत्रयविभागाय पश्चाद्भेद उपेजुषे। शारदा शारदाम्भोजवदना वदनाम्भुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां ददाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण। वासा कुन्देन्दुशङ्कस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेजं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। सुरासुरसेवितपादपङ्कजाकरे विराजत्कमनीयपुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा। नमस्तस्मै मुनीशाय श्रीयुताय तपस्विने स्तब्धज्ञानाधिवासाय तस्मै वाल्मीकये नमः। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषं। गोष्पदीकृतवाराशीं वशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनीय काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं। वाल्मीकिस्मृतिमन्दरेण मतितः सीता रमासम्भवः सुग्रीवामरभूरुहोऽङ्गदगजः सौमित्रिचन्द्रोदयः वातोत्पन्नमणिर्विभीषणसुदः पौलश्च हालाहलः। श्रीरामायणदुग्धसिन्धुरमलो भूयात् स नः श्रेयसे। यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु। जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवं संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतं। तदुपगतसमाधिसन्धियोगं सुमधुर उपनार्तवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामजध्वं। वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायण महानदी। श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहभुवनं काण्डग्राहमहामीनं वन्दे रामायणार्णवं। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद्रामायणात्मना। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे। मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम्। व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः। शत्रुघ्नो भरतश्च पार्श्वदलयोर्वाय्वादिकोणेषु च। सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जम्भवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम्। कालाम्भोदरकान्तिकान्तमनिशं वीरासनाध्यासितं। मुद्रां ज्ञानमयीं ददानमपरं हस्ताम्बुजं जानुनी। सीतां पार्श्वगतां सरोरुहकरां विद्युन्निभां राघवं। भास्वन्तं मकुटाङ्गदादिविधा कल्पोज्ज्वलाङ्गं भजे। माता रामो मत्पिता रामचन्द्रः। भ्राता रामो मत्सखा राघवेशः। सर्वस्वं मे रामचन्द्रो दयालुः। नान्यं दैवं नैव जाने न जाने। कारुण्यामृतनीरमाश्रितजनश्रीचातकानन्ददं। शार्ङ्गाकण्डलचापमम्बुजभवोऽग्रेन्द्रादिबर्हिष्णदं। चारुस्मेरमुकोल्लसज्जनकसौदामिनीशोभितं। श्रीरामाम्बुदाश्रये अखिलजगत्संसारतापापहम्। साकेतशरदिन्दुकुन्दधवले सौधे महामण्टपे। पर्याप्ता पर्यास्तागरुधूपदीपललिते कर्पूरदीपोज्ज्वले। सुग्रीवाङ्गदजाम्बवत्परिवृतं सौमित्रिणा सेवितं। लीलामानुषविग्रहं रघुवरं रामं भजे श्यामलम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां तस्मात् श्री गुरवे नमः। आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमेढ्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। ॐ अस्य श्री सुन्दरकाण्ड महामन्त्रस्य भगवान् हनुमान् ऋषिः अनुष्टुप् छन्दः। श्री जगन्माता सीता देवता श्रीं बीजं स्वाहा शक्तिः सीताजी कीलकं। श्री सीता प्रसाद सिद्ध्यर्थं सुन्दरकाण्ड पारायणे विनियोगः। भगवद्धनुमऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्रीमज्जगन्माता सीताजी नमः। हृदि श्रीं बीजाय नमः। गुह्ये स्वाहा शक्तये नमः। पादयोः सीताजी कीलकाय नमः। सर्वाङ्गे ॐ सीताजी अङ्गुष्ठाभ्यां नमः। विदेहराजस्ताजी तर्जनीभ्यां नमः। रामसुन्दर्यै मध्यमाभ्यां नमः। हनुमत्समाश्रिताजी अनामिकाभ्यां नमः। भूमिसुताजी कनिष्ठिकाभ्यां नमः। ॐ शरणं भजे करतलपृष्ठाभ्यां नमः। ॐ सीताजी नमः। विदेहराजसुताजी शिरसे स्वाहा। रामसुन्दर्ये शिखाजी वषट्। हनुमत्समाश्रिताजी कवचायहुं। भूमिसुताजी नेत्रत्रयाय वौषट्। शरणं भजे इत्यस्त्राय पट्। भूर्भुवस्वरो निर्बन्धः। ध्यानम् सीतामुदारचरितां विदिशाम्ब विष्णुबन्ध्यां त्रिलोकजननीं शतकल्पवल्लीं। हेमैरनेकमणिरञ्जितकोटिभागैर्भूषाचयैरनुदिनं सहितं नमामि। ॐ श्रीं सीतायै नमः। ॐ आवाहयामि ध्यायामि आवाहयामि सर्वोपचारार्थे अक्षतान् समर्पयामि। मङ्गलनीराजनं समर्पयामि। मङ्गलनीराजनं नीराजनं धूपदीपाग्निमङ्गलनिरोधनं। ओम श्री श्री सीतायै 1, 2. रामचंद्रं नमाम्यहं जनकराजपुत्रीं देवीं सर्वरसप्रदायिनीं रामवल्लभां देवीं रक्षमां करुणाकरीं कालीन योगे प्रमाणं हरिसत्तमा हनुमान् रमाय नमः गन्धदेवताभ्यो नमः मङ्गलनीराजनं समर्पयामि। ಜಯಂತ ನೀನು ಏನು ಸುಳ್ಳು ಕಣ್ಣು ಸುಳ್ಳು ಹಾಕೋದು என்ன ಸುಳ್ಳು.